सौन्दर्यलहरी श्लोकं 1-5 शिवशक्त्या युक्तः यदि भवति शक्तप्रभवितुं न चेदेवं देवः न खलु कुशलस्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं सोतुं वा कथमकृतपुण्यप्रभवति धनिव्यां सम्पांशुं तव चरणपङ्केरुहभवं विरिञ्च सञ्चिन्वन् विरचयति लोकानविकलं महत्यैनं शौरिः कथमपि सहस्रेण शिरसां हरसंशुद्धैनं भजति भसितो धूलनविधिम् अविद्यानाम् अन्तस्तिमिरमिहिरद्दीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्ता मणिगुणनिकजन्मजलदौ निमग्नानां दंष्ट्र मुररिपुवराहस्य भवति त्वदन्यपाणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यविनय भयात्रातुं धातुं फलमपि च वाञ्छास्समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननी पुरन्नारि भूत्वा पुररिपुमपि शोभं मनयत् स्मरोऽपि त्वां नत्वा प्रतिनयनलेखेन वपुष मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्